कल्याणायतपूर्णचन्द्रवदना प्राणेश्वरानन्दिनी पूर्णतरां परेशमहिषीं पूर्णामृता स्वादिनी सम्पूर्णां परमोत्तमामृतकलां विद्यावतीं भारतीं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् एकारादिसमस्तवर्णविविधाकारैकचिद्रूपिणी चैतन्यात्मकचक्रराजनिलयां चक्रान्तसञ्चारिणी भावाभावविभाविनीं भवपरां सद्भक्तिचिन्तामणीं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् ईशाधृक्परयोगबृन्दविदितां स्वानन्दभूतां परां पश्यन्तीं तनुमध्यमां विलसिनीं श्रीवैखरीरूपिणीम् आत्मानात्मविचारिणीं विवरगां विद्यां त्रिबीजात्मिकां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् लक्ष्यालक्ष्यनिरीक्षणां निरुपमां रुद्राक्षमालाधरां त्र्यक्षार्धकृतिदक्षवंशकलिकां दीर्घाक्षि दीर्घस्वरां भद्रां भद्रवरप्रदां भगवतीं भद्रेश्वरीं मुद्रिणीं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् ह्रीं बीजागतनादबिन्दुभरितां ओङ्कारनादात्मिकां ब्रह्मानन्दघनोदरीं गुणवतीं ज्ञानेश्वरीं ज्ञानदाम् इच्छाज्ञानकृतीं महीगतवतीं गन्धर्वसंसेवितां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् हर्षोन्मत्तसुवर्णपात्रभरितां पीनोन्नतां घूर्णितां हुङ्कारप्रियशब्दजालनिरतां सारस्वतोल्लासिनीं सारासारविचारचारुचरितां वर्णाश्रमाकारिणी श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् सर्वेषाङ्गविहारिणीं सकरुणां सन्नादिनीं नादिनीं संयोगप्रियरूपिणीं प्रियवतीं प्रीतां प्रतापोन्नतां सर्वान्तर्गतशालिनीं शिवतनु सन्दीपिनीं दीपिनीं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् कर्मविवर्जितां कुलवतीं कर्मप्रदां कौलिनीं कारुण्याम्बुधि सर्वकामनिरतां सिन्धुप्रियोल्लासिनीं पञ्चब्रह्मसनातनासनगतां गेयां सुयोगान्वितां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् हस्त्युत्कुम्भनिभस्तनद्वितयतः पीनोन्नता दानभा हाराद्याभरणां नरेन्द्रविनुतां शृङ्गारपीठालयां
योन्याकारकयोनिमुद्रितकरां नित्यां नवार्णात्मिकां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीं लक्ष्मीलक्षणपूर्णभक्तवरदां लीलाविनोदस्थितां लाक्षारञ्जितपादपद्मयुगळां ब्रह्मेन्द्रसंसेवितां लोकालोकितलोककामजननीं लोकाश्रयाङ्कस्थितां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीं ह्रीङ्काराश्रितशङ्करप्रियतनुं श्रीयोगपीठेश्वरी माङ्गल्यायुतपङ्कजाभनयनां माङ्गल्यसिद्धिप्रदां तारुण्येन विशेषिताङ्गसुमहालावण्यसंशोभितां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीं सर्वज्ञानकलावतीं सकरुणां सर्वेश्वरीं सर्वगां सत्यां सर्वमहीं सहस्रदलजां सत्त्वार्णवोपस्थितां सङ्गासङ्गविवर्जितां सुखकरीं बालार्ककोटिप्रभां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीं आदिक्षान्तसुवर्णबिन्दुसुतनुं सर्वाङ्गसंशोभितां नानावर्णविचित्रचित्रचरिता चातुर्यचिन्तामणि चित्रानन्दविधायिनीं सुचपलां कूटत्रयाकारिणीं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीं लक्ष्मीशानविधीन्द्रचन्द्रमकुटाद्यष्टाङ्गपीठाश्रितां सूर्येन्द्वग्निमयैकपीठनिलयां त्रिस्थां त्रिकोणेश्वरीं गोप्त्रीं गर्वनिगर्वितां गगनगां गङ्गागणेशप्रियां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीं ह्रीङ्कूटत्रयरूपिणीं समयिनीं संसारिणीं हंसिनीं वामाचारपरायणीं सुकुलजां बीजावतीं मुद्रिणीं कामाक्षीं करुणार्द्रचित्तसहितां श्रीं श्रीं त्रिमूर्त्यम्बिकां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीं या दिव्या शिवकेशवादिजननी या वै जगन्मोहिनी या ब्रह्मादिपिपीलिकान्तजगदानन्दैकसन्दायिनी या पञ्चप्रणवद्विरेफलनिनी या चित्कलामालिनी सा पायात्परदेवता भगवती श्रीराजराजेश्वरी।